श्रीगणेशाय नमः। अथ श्री वामन स्तोत्र। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्री रसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम् येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरुः कुठारं देवो जगद्योनिरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानि वस्तेन बलं वपुंसि। श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति
यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम् येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरुः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानि वस्तेन बलं वपुंसि श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम् येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरुः कुठारं देवो जगद्यो निरयं महात्मा
सषोडशांसेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानिवस्तेन बलं वपुंसि श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवानन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम् येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरुः कुठारं देवो जगद्यो निरयं महात्मा सषोडशांसेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानिवस्तेन बलं वपुंसि श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवानन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति
तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्री रसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम् येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरुः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानि वस्तेन बलं वपुंसि श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवानन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्री रसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम् येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम्
अशेष संसारतरुः कुठारम् देवो जगद्यो निरयं महात्मा षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानिवस्तेन बलं वपुंसि। श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवानन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्री रसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम् येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेष संसारतरुः कुठारं देवो जगद्यो निरयं महात्मा षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानिवस्तेन बलं वपुंसि। श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवानन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः
यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं। भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यम्। न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यम्। रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्री रसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य। स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम्। येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम्। अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरुः कुठारम्। देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानि वस्तेन बलं वपुंसि। श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवानन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः। यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं। भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यम्। न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यम्। रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्री रसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य। स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम्। येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम्। अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां
नमामि तं देवमनन्तमीशम् अशेषसंसारतरुः कुठारम् देवो जगद्यो निरयं महात्मा षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानिवस्तेन बलं वपुंसि श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्री रसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम् येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरुः कुठारम् देवो जगद्यो निरयं महात्मा षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानिवस्तेन बलं वपुंसि श्रीवामनदेवार्पणमस्तु। लोमहर्षण उवाच देवदेवो जगद्योनिर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंसेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः
यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्त्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शग्रहित्री रसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारम् येनैकदंष्ट्रेण समृद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसित्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णेन च येन गर्भे हृतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरुः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानि वस्तेन बलं वपुंसि श्रीवामनदेवार्पणमस्तु।